श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः वाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः हनुमदाश्रितः कौसलेयः खरध्वंसी विराधवद पण्डितः विभीषण परित्राता हरकोदण्डखण्डनः सप्ततालप्रभेता च दशग्रीवशिरोहरः जामदग्न्य महादर्प ददनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता हन्ता त्रिमूत्रीस्त्रीगुणात्मकः त्रिविक्रमस्त्रीलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोक रक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो मित्रो जगद्गुरुः वृक्षवानरसङ्घाति चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवाधिदेवश्च मृतवानरजीवनः मायामारी च हन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदारः सुग्रीवेप्सितराजदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः आदिपुरुषः परमपुरुषो महापुरुषः एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरो दत्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवाराशिः सर्वधितमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवा साधनुर्धरः सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः विभीषण प्रतिष्ठाता सर्वावगुणावर्जितः परमात्मा परम् ब्रह्म सच्चिदानन्दविग्रहः परम् ज्योतिः परम् धामा पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः श्रीरामाष्टोत्तरशतम् भवता परिवारकम् सम्पत्करम् द्विसन्ध्यासु पठताम् भक्तिपूर्वकम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः इति श्रीरामाष्टोत्तरनाम स्तोत्रम्